दशमस्कन्धः अथाष्टषष्टितमोऽध्यायः 68th chapter श्लोका 1 श्रीशुक उवाच दुर्योधनसुतां राजन् लक्ष्मणां समितिञ्जयः स्वयंवरस्तामहरत् साम्भोजाम्बवती सुतः कौरवा कुपिता ऊचुः दुर्विनीतोऽयमर्भकः तदर्थीकृत्य न कन्यामकामाहरदत्बलात् पत्नीतेमं दुर्विनीतं किं करिष्यन्ति वृष्णयः येस्मत्प्रसादोपचितां दत्ता नो भुञ्जते महीम् निगृहीतं सुतं श्रुत्वा यद्येषन्तीह हृष्टयः भग्नदर्पाशमं यान्ति प्राणा इव सुसंयताः इति कर्णशलो भूरिः यज्ञकेतुः सुयोधनः साम्बमारेभिरे बद्धुं कुरु वृद्धानुमोदिताः दृष्ट्वानुधावतः साम्बः दार्धराष्ट्रान् महारथः प्रहृत्य रुचिरं चापं दस्तो सिंह इवैकलः तं ते जिगृक्षवः क्रुद्धाः तिष्ठ तिष्ठेति भाषिणः आसाद्य धन्विनो बाणैः कर्णाग्रण्यः समाकिरन्
सोपविद्ध कुरु श्रेष्ठ कुरु बिर्यदु नन्दनः नामृष्यत्तद् अचिन्त्यार्धः सिंहः क्षुद्रमृगैरिव विस्फूर्ज्य रुचिरं चापं सर्वान् विद्यादसायकैः कर्णादीन् षड्रथान् वीरान् तावद्भिः युगपत् पृथक् चतुर्भिः चतुरो वाहानीकैकेन च सारथीन रतिनश्च महेश्वासादस्य तत्तेभ्य पूजयत् तं तु ते विरतं चक्रुः चत्वारः चतुरो हयान् एकस्तु सारथिं जज्ञे चिच्चेदान्यः शरासनम् तं बद्ध्वा विरतीकृत्य कृच्छ्रेण कुरवो युधि कुमारं स्वस्य कन्यां च स्वपुरं जयिनो विशन् तच्छ्रुत्वा नारदोक्तेन राजन् सञ्जातमन्यवः कुरून् प्रत्युद्यमं चक्रुः ग्रसेणः प्रचोदिताः सान्त्वयित्वा तु तान् रामः सन्नद्धान् वृष्टिपुङ्गवान् नैषत् कुरूणां वृष्टीनां कलिं कलिमलापकः जगामहास्तिनपुरं रथेनादित्यवर्चसा ब्राह्मणैः कुलवृद्धैश्च वृतश्चन्द्रैव ग्रहैः
गत्वा गजाह्वयं रामः बाह्योपवनमास्थितः उद्धवं प्रेषयामास धृतराष्ट्रं बुभुत्सया सोऽभिवन्द्याम्बिकापुत्रं भीष्मं द्रोणं च बाह्लिकम् दुर्योधनं च विधिवत् राममागतमब्रवीत् तेति प्रीताः तमाकर्ण्य प्राप्तं रामं सुहृत्तमम् तम् अर्चयित्वा विययुः सर्वे मङ्गलपाणयः तान् संगम्य यथा न्यायं गामध्यं गामर्घ्यं च न्यवेदयन् तेषां एतत् प्रभावज्ञाः प्रणेमुः शिरसा बलम् बन्धून् कुशलिनः श्रुत्वा पृष्ट्वा शिवमनामयम् परस्परमथो रामः बभाषे अविक्लवं वचः उग्रसेन क्षितीशेषो यद्व आज्ञापयत् प्रभुः तदव्यग्रादियः श्रुत्वा कुरुध्वं मा विलम्बितम् यद्यूयं भगवस्त्वेकं जित्वा धर्मेण धार्मिकम् अबध्नीतातमतं दृश्ये बन्धूनाम् ऐक्यकाम्यया
वीर्य शौर्य बलोन्नद्धम् आत्मशक्ति समं वचः पुरवो बलदेवस्य निशम्योचुः प्रकोपिताः अहो महच्चित्रमिदं कालगत्या दुरत्यया आरुरुक्षति उपानद्वै शिरो मुकुटसेवितम् आरुरुक्षत्युपानद्वै शिरो मुकुटसेवितम् एते यौनेन सम्बद्धाः सखशय्यासनाशनाः दृष्टयः तुल्यतामीता अस्मद्दत्त नृपासनाः चामरव्यजने शङ्खमातपत्रं च पाण्डुरम् किरीटमासनं शय्यामुजन्ती यस्तदुपेक्षया अलं यदूनां नरदेवलाञ्छनैः दातुः प्रतीपैः फणिनामिवावृतम् येष्मत्प्रसादोपचिता हि यादवा आज्ञापयत्यद्य गतत्र पावत ततमिन्द्रोऽपि कुरुभिः भीष्मद्रोणार्जुनादिभिः अदत्तम् अवरुन्धीत सिंहग्रस्तमिवोरणः श्रीहरये नमः। जीवनस्मरणं